నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం సుస్వాగతం శ్రావణ మాస సోమవారం రోజు చంద్రశేఖర్ అష్టకాన్ని పారాయణించద్దు అనారోగ్య సమస్యలతో బాధపడుతున్నవారు మృత్యు భయంతో బాధపడుతున్నవారు తీవ్రమైన అనారోగ్యంతో భయాందోళనకు గురవుతున్నవారు ఈ చంద్రశేఖర అష్టకాన్ని శివాలయంలో శివార్చన చేసిన తర్వాత శివాలయంలో కూర్చొని ఈ చంద్రశేఖర్ అష్టకాన్ని పదకొండు మార్లు పట్టించండి మనస్సు తేలికగా ఉంటుంది ఆ చంద్రశేఖరుడి అనుగ్రహంతో అనారోగ్య సమస్యలన్నీ తీరిపోతాయి అనడంలో సందేహం లేదు అత్యంత శక్తివంతమైన ఈ చంద్రశేఖరాష్టకాన్ని ప్రతినిత్యం పఠించండి పరమేశ్వరుడి అనుగ్రహానికి పాత్ర అవ్వండి చంద్రశేఖరాష్టకం చంద్రశేఖర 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 పాహిమాం चन्द्रशेखर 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 रक्ष मां रत्नसानुचरासनं रचता त्रिशृङ्गनिकेतनं शिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकं क्षिप्रदग्धपुरत्रयं त्रिदशालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति मयि यमा पञ्चपादपपुष्पगन्धिपदम्बुजद्वयशोभितं पाललोचनजातपावकदक्तमन्मदविग्रहं भस्मदिक्तकलेवरं भवनाशनं भवमव्ययम्

चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमा यक्षराजसकं बगाक्षहरं भुजङ्गविभूषणं शैलराजसुतः परिष्कृतचारुवामकलेबरं क्ष्वेलनीलगलं परश्वदधारिणं मृगधारिणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमा कुण्डलीकृतकुण्डलीश्वरकुण्डलं वृषवाहनं नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाेषजम् भवरोगिणां अखिलापदामपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं भुक्तिमुक्तिफलप्रदं सकलागसङ्गनिबर्हणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमा भक्तवस्थलमर्चितं निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परमप्रमेयमनुत्तमं सोमवारिण सोमपानिलकाकृतिम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमा पुनरेव पालनतत्परं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनाथयूतसमन्वितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यम मृत्युभीतिमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कृत्र च यः पटेन्न हि ततस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरं चन्द्रशेखर एव तस्य ददाति मुक्तिमयात् नता इति श्रीचन्द्रशेखराष्टकं सम्पूर्णम् ॐ नमः शिवाय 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 नमः शिवा नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ ॐ नमःमः शिवा नमः शिवाय ॐ नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय